सहस्राणि सहस्राणि सहस्रशो ये ये सहस्राणि सहस्राणि सहस्रशो ये सहस्रशो ये रुद्रा रुद्रा ये सहस्रशो ये रुद्रा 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 ये रुद्रा रुद्रा ये रुद्राधि रुद्रा रुद्रा भूम यामय रुद्रा रुद्रा भूम Om ya, Om ya, Om ya, Om ya. Yedakum sahasrayo jane tesham. Yedakum sahasrayo jane va sahasrayo jane tesham. Yedakum sahasrayo jane va sahasrayo jane bhaganvani dhanvani sahasrayo jane bhaganvani sahasrayo jane Dhanvani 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 dhanmasi dhanmasi dhanvani dhanvani dhanmasi dhanvani dhanmasi dhanvani dhanmasi dhanmasi mahati mahatyasmin asmin mahatyan nave mahatyasmin asmin mahatyan nave mahati mahatyan nave antarikshe nave mahati mahatyan nave antarikshe nave Antarikshe bhava adhyati bhava antarikshe bhava adi adhyati bhava adi Nilagriva Srigandha Nilagriva Srigandha sarva Srigandha Nilagriva Srigandha sarva Nilagriva Nilagriva Srigandha sarva Srigandha sarva Srigandha sarva Srigandha iti siti Srigandha sarva Kshamajara athoda Kshamajara iti Kshamajara Nilagriva Srigandha Nilagriva Srigandha Divandivagam Srigandha Nilagriva Srigandha Nilagriva Srigandha Divandivagam Srigandha Divagam Rudra Divagam Srigandha Divagam Rudra Rudra Divandivagam Rudra Upashrita Rudra Divandivagam Rudra Upashrita Rudra Upashrita Idyupashrita Vrikshesha Spinjara Vrikshesha Spinjara Nilagriva Spinjara Vrikshesha Spinjara Nilagriva Spinjara Nilagriva Vilodita Nilagriva Spinjara Nilagriva Vilodita Nilagriva Vilodita Nilagriva Vilodita Bhutana ye Bhutana Madhipatayo Vishikasa Madhipatayo Bhutana Madhipatayo Vishikasa Madhipatayo Vishikasa Kapardino Vishikasa Madhipatayo Vishikasa Kapardina Madhipatayo Ityadi Vishikasa Kapardino Vishikasa Kapardina Vishikasa Vishikasa Kapardina Andheshwande Vividhyanti Vidyante
पात्रेषु पिबतः पात्रेषु पात्रेषु पिबतो जनान् जनान् पिबतः पात्रेषु पात्रेषु पिबतो जनाने जनान् पिबतो जनाने जनाने पथां पथाञ्ये पथां पतिरक्षय पतिरक्षय पथाञ्ये पथां पतिरक्षय पथां पतिरक्षय पतिरक्षय पथां पथां पतिरक्षय ऐलपदा ऐलपदा पतिरक्षय पथां पथां पतिरक्षय ऐलपदा रक्षय ऐलपदा ऐलपदा पतिरक्षय पतिरक्षय ऐलपदा यव्विरो यव्विरो ऐलपदा पतिरक्षय पतिरक्षय ऐलपदा यव्विरः रक्षय पति रक्षयः ऐलपदा यव्विरो यव्विरो ऐलपदा ऐलपदा यव्विरः यव्विरः तीर्थानि तीर्थानि ये तीर्थानि प्रचरन्ति प्रचरन्ति तीर्थानि ये तीर्थानि प्रचरन्ति तीर्थानि प्रचरन्ति प्रचरन्ति तीर्थानि तीर्थानि प्रचरन्ति शिखामन्तः शिखामन्तः प्रचरन्ति तीर्थानि तीर्थानि प्रचरन्ति शिखामन्तः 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 प्रचरन्ति प्रचरन्ति शिखामन्तो निशङ्किनो निशङ्किनः शिखामन्तः शिखामन्तो प्रचरन्ति शिखामन्तो निशङ्किनः चरन्ति प्राचरन्ति शिखामन्तो निशङ्किनो निशङ्किनः शिखामन्तः शिखामन्तो निशङ्किनः शिखामन्तः एतावन्तः एतावन्तो ये एतावन्तश्च एतावन्तो ये एतावन्तश्च एतावन्तश्च एतावन्त एतावन्तश्च भूयागुं सो भूयागुं सश्चैतावन्त एतावन्तश्च भूयागुं भूयागुं सो भूयागुं सश्च भूयागुं सश्च भूयागुं सश्च भूयागुं सश्च भूयागुं सश्च भूयागुं सो भूयागुं सश्च दिशो दिशश्च भूयागुं सो भूयागुं सश्च दिशः दिशो दिशश्च दिशो रुद्रा रुद्रा दिशश्च दिशो रुद्रा रुद्रा दिशो दिशो रुद्रा विदस्तिरे विदस्तिरे रुद्रा दिशो दिशो रुद्रा विदस्तिरे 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 रुद्रा रुद्रा विदस्तिरे अस्तिरे शाकं सहस्रयोधने सहस्रयोधने तेषां तेषाकं सहस्रयोधने भावसहस्रयोधने तेषां तेषाकं सहस्रयोधने वा सहस्रयोधने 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 वधन्वानि सहस्रयोधन इति सहस्रयोधने धन्वानि धन्मसि धन्वानि धन्वानि धन्मसि नमो रुद्रेभ्यो रुद्रेभ्यो नमो नमो रुद्रेभ्यो ये रुद्रेभ्यो नमो नमो रुद्रेभ्यो ये रुद्रेभ्यो रुद्रेभ्यो ये पृथिव्या पृथिव्या ये रुद्रेभ्यो रुद्रेभ्यो ये पृथिव्या पृथिव्या ये पृथिव्या ये पृथिव्या ये पृथिव्या ये पृथिव्या ये पृथिव्या पृथिव्या ये अंतरिक्षे अंतरिक्षे ये पृथिव्या पृथिव्या ये अंतरिक्षे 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 ये अंतरिक्षे ये अंतरिक्षे ये अंतरिक्षे ये अंतरिक्षे ये अंतरिक्षे अंतरिक्षे ये दिव्य अंतरिक्षे अंतरिक्षे ये दिव्य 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 ये दिव्येशां येषां दिव्ये दिव्येशां दिव्येशामन्नमन्नयेषां दिव्येशामन्नं येषामन्नमन्नयेषां वातो वातो येषां येषामन्नं वातः वातो वातो नमन्नं वातो वर्षं वर्षं वातो नमन्नं वातो वर्षं वातो वर्षं वर्षं वातो वातो वर्षमिषमिषवो वर्षं वातो वातो वर्षमिषवा वर्षमिषवो वर्षं वर्षमिषमस्तेभ्यस्तेभ्यस्तेभ्यमिषवो वर्षमिषमस्तेभ्यः इषवस्तेभ्यदिशवैषवस्तेभ्यो दशदशस्तेभ्यदिशवैषवस्तेभ्यो दशेभ्यो दश प्राचे प्राचे दशेभ्यस्तेभ्यो दश प्राचे दश प्राचे प्राचे दश दश प्राचे दश दश प्राचे दश दश प्राचे दश प्राचे दश दश प्राचे प्राचे दश दक्षिणा दक्षिणा दश प्राचे प्राचे दश दक्षिणा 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 दश दश दक्षिणा दश दश दक्षिणा दश दश दक्षिणा दश दक्षिणा दश दश दक्षिणा दक्षिणा दश प्रदेशे प्रदेशे दश दक्षिणा दक्षिणा दश प्रदेशे दश प्रदेशे प्रदेशे दश दश प्रदेशे दश दश प्रदेशे दश दश प्रदेशे दश प्रदेशे दश दश प्रदेशे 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 दश प्रदेशे प्रदेशे प्रदेशे
शतशोति चेत शतशोति चेत शतशोति चेत शतशोति देवदे चेत सोद्वा ऊर्ध्वा शोति देवदे चेत सोद्वा ऊर्ध्वा शतशोद्वास्तेभ्यस्तेभ्य ऊर्ध्वा शतशोद्वास्तेभ्यः ऊर्ध्वास्तेभ्यस्तेभ्य ऊर्ध्वा ऊर्ध्वास्तेभ्यो नमो नमस्तेभ्य ऊर्ध्वा ऊर्ध्वास्तेभ्यो नमः नमो नमस्तेभ्यस्तेभ्यो नमस्ते ते नमस्तेभ्यस्तेभ्यो नमस्ते नमस्ते ते नमो नमस्ते नमस्ते नमो नमस्ते नः नो हस्ते ते नो मृडयन्तु मृडयन्तु हस्ते ते नो मृडयन्तु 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 नाना मृडयन्तु ते मृडयन्तु नाना मृडयन्तु ते मृडयन्तु ते मृडयन्तु मृडयन्तु ते यन्ते मृडयन्तु मृडयन्तु ते यन्ते ते यन्तिष्मायन्ते ते यन्तिष्मः ग्रीष्मायं ग्रीष्माय ग्रीष्मायं ग्रीष्माय ग्रीष्मायश्च जयो ग्रीष्मायश्च जयोश्च नश्च नश्च च नोद्वेष्टिनश्च च नोद्वेष्टि सुगंधि यजामहे त्र्यंबकं त्र्यंबकं यजामहे सुगंधि त्र्यंबकमित्रे अंबकं यजामहे सुगंधिकं सुगंधिं यजामहे यजामहे सुगंधिं पुष्टिवर्धनं पुष्टिवर्धनकं सुगंधिं यजामहे यजामहे सुगंधिं पुष्टिवर्धनं सुगंधिं पुष्टिवर्धनं पुष्टिवर्धनकं सुगंधिं सुगंधिं पुष्टिवर्धनं सुगंधिमिति सुगंधे पुष्टिवर्धनमिति पुष्टिवर्धनं वारुकमिव बन्धनादिवोर्वारुकमिव बन्धनात् बन्धनादिवेव बन्धनात् नृत्यार्बन्धनादिवेव बन्धनात् बन्धनात् नृत्यार्मुक्षीय नृत्यात् बन्धनात् नृत्यार्मुक्षीय नृत्यामुक्षीय मामुक्षीय नृत्यामुक्षीय मुक्षीय मामृतात् जीवातुर्जीवातुं मे जीवातुश्च जीवातुं मे जीवातुश्च जीवातुर्जीवातुश्च मे च जीवातुर्जीवातुश्च मे दीर्घायुत्वं दीर्घायुत्वं मे च मे दीर्घायुत्वं दीर्घायुत्वं मे दीर्घायुत्वं च दीर्घायुत्वं मे दीर्घायुत्वं च दीर्घायुत्वं च दीर्घायुत्वं दीर्घायुत्वं च मे च दीर्घायुत्वं दीर्घायुत्वं च मे दीर्घायुत्वं इति दीर्घायुत्वं च मे च मेन मित्रं मे च मेन मित्रं मित्रं मे मेन मित्रं च जान मित्रं मे मेन मित्रं च मित्रं च जान मित्रं च मे जान मित्रं च मे मे भयं मे च मे भयं मे भयं च भयं मे भयं च भयं मे च भयं च मे च मे सुगं मे च मे सुगं मे सुगं च सुगं मे सुगं च सुगं च मे च सुगं च मे च मे सुगं मे च मे शयनं मे च मे शयनं मे शयनं च शयनं मे शयनं च शयनं च मे च शयनं च मे मे च मे सुषा मे च मे सुषा
सुखिनो